सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। वेदो नित्यमधीयतां तदुदितं कर्मस्वनुष्ठीयतां तेनेशस्य विधीयतामपचितिः काम्ये मतिस्त्यज्यताम् पापौघः परिधूयतां भवसुखे दोषोऽनुसन्धीयताम् आत्मेच्छाव्यवसीयतां निजगृहात् तूर्णं विनिर्गम्यताम् आत्मेच्छाव्यवसीयतां निजगृहात् तूर्णं विनिर्गम्यताम्। भगवता शंकराचार्येण विरचितः अयं ग्रन्थः साधना पंचकमिति। अत्र वयम् आरंभतः किं किम् आवश्यकं साधकस्य जीवने, साधनायाः पथः कथम् आरभ्यते, तस्मिन् विषये अस्माकं संपूर्ण परंपरा, भारतीया या परंपरा अस्ति सा परंपरा अत्र दर्शिता। वस्तुतः भगवतः भाष्यकारस्य शंकराचार्यवर्यस्य वैशिष्ट्यमस्ति कतिचन वाक्यैः एव सम्पूर्णां परंपरामत्र दर्शितवान्। अस्माकम् एषा परंपरा वयं मध्ये अद्य विषये तस्मिन् विषये स्पर्शं करिष्यामः, अतः इदानीम् अधिकं तद्विषये न वदामि। केवलं सामान्यं पूर्वं यथा उक्तमासीत् चत्वारः पुरुषार्थाः भवन्ति: धर्मः, अर्थः, कामः, मोक्षः। चतुर्षु पुरुषार्थेषु त्रयः पुरुषार्थाः परस्परं संलग्नाः सन्ति। चतुर्थः पुरुषार्थः पुरुषार्थत्रयं त्यक्त्वा एव सम्भवति, परन्तु चतुर्थस्य पुरुषार्थस्य कृते अर्थात् मोक्ष पुरुषार्थस्य कृते अन्ये त्रयः पुरुषार्थाः साहाय्यं कुर्वन्ति। अंतःकरण शुद्ध्यर्थं धर्मपालनं, धर्मपालनाय धनं सामर्थ्यम् आवश्यकं, सामर्थ्यम् अर्जयितुं धनम् अर्जयितुं सम्पत्तिः आवश्यकी। अतः कामनाः, अर्थः, धर्मः इति त्रयमपि इच्छाबलमस्ति चेत् सम्पत्तीनाम् अर्जनं भवति, इच्छाबलं नास्ति चेत् सम्पत्तीनाम् अर्जनमपि न भवति। परस्परं त्रयः यथा सम्बद्धाः सन्ति तथैव त्रयाणां सात्विकभावेन यदा कार्ये उपयोगः भवति तदा अंतः शुद्धि भवति। अंतःशुद्धिद्वारा एव मोक्षपुरुषार्थस्य प्राप्तिः। यथा मोक्षपुरुषार्थस्य प्राप्तिः ऋते ज्ञानात् न मुक्तिः इति मंत्रः अस्ति, मंत्रवचनमस्ति। ज्ञानं विना मुक्तिः नास्ति। अतः मोक्षपुरुषार्थस्य अर्थः एव अस्ति मुक्तिः। मुक्त्यर्थं ज्ञानम् आवश्यकं भवति। ज्ञानं तदा संभवति यदा हृदयस्य अंतःकरणस्य स्थितिः तथा भवति। अर्थात् अंतःकरणं तत् श्रोतुम्, अवधारयितुं, तदनुसारं पालयितुम्, आचरणं कर्तुं यदा सिद्धं भवति तदा एव तत्र साफल्यं भवति। अत्र
विगत सप्त सूत्रेषु एषः विषयः अत्र दर्शितः अस्ति कथं आत्मज्ञान प्राप्तये मनसः सज्जता भवेत्, अंतःकरणस्य सज्जता भवेत्, मनः सिद्धं भवेत् तत् श्रोतुम् इति वयं दृष्टवन्तः। आहत्य इदानीं स्थितिः का अस्ति? इदानीम् आत्मज्ञानस्य इच्छा उत्पद्यते, तदपि कथं? यथा प्रथमं वाक्यमस्ति तटस्थ विवेकेन आत्मज्ञानाय इच्छा। एतादृश विषयेषु जगतः पदार्थाः, जगतः कर्माणि, अनन्तरं सुखस्य नित्यत्वं कुत्र अस्ति, नित्यसुखं कथं प्राप्यते, दृश्यमानं यत् सुखमस्ति तत् नित्यं नास्ति, तत्तु केवलम् आभासकमस्ति इत्यादि रूपेण यदा विचारं कुर्मः तदा विचारस्य अन्ते नित्यं सुखं तु कर्म द्वारा न प्राप्यते, नित्यं सुखं तु आत्मसुखमेव अस्ति। यतः आत्मनः सुखमेव नित्यं सुखमस्ति, तत्सुखम् अस्माकं समीपे विद्यमानमस्ति। अतः अस्माभिः केवलम् एतत् सुखं किम् इति ज्ञातुमेव प्रयत्नः करणीयः। यदि मम एव स्वरूपम् अस्ति तर्हि अन्यत्र कुत्रापि भ्रमणस्य आवश्यकता मम नास्त्येव इति ज्ञानमेव पर्याप्तं भवति। परन्तु कथनं बहु सरलम् अस्ति, व्यवहारे वयं पश्यामः चेत् बहु कठिनमेव अस्ति। अतः यदा आत्मज्ञानम् उत्पद्यते तदा आत्मज्ञानस्य कृते अस्माकं मानसिक स्थितिः, अवस्था कथं भवेत्, तस्मिन् विषये अत्र वयम् अद्य किञ्चित् चर्चयिष्यामः। पश्यतु, जीवने बहूनि उत्तरदायित्वानि भवन्ति। बहूनि उत्तरदायित्वानि भवन्ति इत्युक्ते कर्तव्यमस्ति, माता पिता अस्ति चेत् पत्न्याः उत्तरदायित्वं, पुत्राणाम् उत्तरदायित्वं। यदि कुत्रचित् व्यापारं करोति तर्हि व्यापारसम्बन्धे ये संलग्नाः सन्ति तेषां विषये अपि चिन्तनं, तदपि उत्तरदायित्वम्। अर्जितं धनं नष्टं न भवेत्, तदपि एकम् उत्तरदायित्वं। पुनः यथा अस्माकं गृहे पञ्चसदस्याः सन्ति तर्हि पञ्चसदस्यैः सह तेषां मध्ये कश्चन सम्बन्धः भवति, कश्चन पिता पुत्री, पुत्रः माता भगिनी, पुत्रस्य कृते माता अस्ति, पिता अस्ति, भगिनी अस्ति, भ्राता अस्ति, भगिन्याः कृते भ्राता अस्ति, पिता अस्ति, माता अस्ति, मातुः कृते पुत्रः अस्ति, पुत्री अस्ति, पतिः अस्ति। सर्वेषां परस्परं सम्बन्धः भवति। सम्बन्ध अनुसारं सर्वैः सह व्यवहारः, तद्रक्षणं भवति। अतः यथा गृहे सम्बन्धः तथैव गृहस्य अन्यगृहेभ्यः अपि सम्बन्धाः भवन्ति। ते सम्बन्धाः अपि त्रिधा भवन्ति। एकं तु प्रतिवेशिनः सन्ति। आवश्यकं नास्ति प्रतिवेशी अस्माकं कुटुम्बजनः भवेत्, अन्य कुटुम्बस्य जनः भवति, परन्तु समीपे गृहमस्ति, प्रतिवेशी अर्थात् नेबर। एवं तैः सह सम्बन्धः, तेषां बहूनि कार्याणि भवन्ति, तेषामपि अपेक्षाः भवन्ति, अस्माकम् अपेक्षाः भवन्ति, परस्परं साहाय्यं भवति। तथा द्वितीयविधमस्ति अस्माकं साक्षात् रक्तसम्बन्धः, अर्थात् अस्माकं वंशपरम्परायां। तृतीयं भवति अस्माकं रक्तसम्बन्धः नास्ति, परन्तु सम्बन्धेन सम्बन्धः। यथा कुत्रचित् पुत्री विवाहिता, कुतश्चित् बालिका आनीता, यस्मात् गृहात् बालिका आनीता
तत्र अस्माकं रक्तसम्बन्धः नास्ति, परन्तु सम्बन्धेन सम्बन्धः अभवत्। अतः समाजे परस्परम् एतत् सर्वं संलग्नम् अस्ति। यथा गृहसम्बन्धेषु विचारः तथैव व्यापारसम्बन्धेषु अपि विचारः भवति। तत्र मित्रवर्गः भवति, आपद्वर्गः भवति, शत्रुवर्गः अपि भवति। ये अस्माकं समीपे कार्यं कुर्वन्ति तादृशाः ते अपि भवन्ति, अधिकारिणः ज्येष्ठाः अपि। अतः एवं यदा जीवने एतादृक् बहूनि कार्याणि सन्ति तदा तत्र आत्मविचारस्य कृते समयः कुत्र लभ्यते? कष्टकरमेव अस्ति। एतदर्थम् अस्माकं परम्परा अस्ति, अस्तु विद्यावस्थायाम् अर्थात ब्रह्मचर्यावस्थायां विद्यां सम्पाद्य अनन्तरं कौटुम्बिकव्यवहारं सर्वं करोतु। कौटुम्बिकव्यवहारं सर्वं सम्पाद्य तदनन्तरम् आत्मानं किञ्चित् उत्तरदायित्वेभ्यः मोचयतु, बहिः करोतु। सा एव प्रक्रिया अस्माकं भवति। विविध उत्तरदायित्वेभ्यः बहिरागन्तुं प्रकरणं। ततः किं किं करणीयमिति अग्रे चिन्तयामः, विषयाः आगच्छन्ति। एवम् एकवारं यदि अस्माकं मनसि आत्मज्ञानस्य विषये इच्छा उत्पन्ना अस्ति तर्हि एषा इच्छा वस्तुतः किमस्ति? बहु सूक्ष्म इच्छा अस्ति, वो स्थूला नास्ति, प्रबला नास्ति। अतः यथा बीजस्य कृते अस्माकं एक कुत्रचित् वयं बीजं वपामः वयं, तदा तदर्थं तस्य भूमेः निर्माणम्, एकं वातावरणं दद्मः, किञ्चित् गर्तं कृत्वा स्थापयामः, तत्र संरक्षणं भवति, अंकुरितं भवति। यदा अंकुरः बहिरागच्छति तदा तदंकुरम् अन्ये पशवः पक्षिणः न खादन्तु, न खादेयुः, तथा रक्षणं कुर्मः। एवं कृत्वा सः एव बीजः अंकुरतां प्राप्य वर्धते। तदनन्तरं तस्मिन्नेव पुष्पाणि आगच्छन्ति, फलानि आगच्छन्ति। यथा यादृक् बीजः तथा तादृक् फलं तत् प्राप्यते। एवं अत्र एषः यः प्रश्नः अस्ति, गृहं त्यक्त्वा बहिर्गमनस्य आत्मज्ञानेन सह कः सम्बन्धः इति अत्र अवधानं करणीयं भवति। कोऽपि सम्बन्धः नास्ति। आत्मज्ञानं यत्र कुत्रापि प्राप्तुं शक्यते। आत्मज्ञानस्य कृते एकं वातावरणम् आवश्यकम्। आत्मज्ञानस्य कृते शास्त्रोपदेशकः आवश्यकः, शास्त्राणि उपदिशतु। आत्मज्ञानस्य कृते चिन्तनं कर्तुं, विचारं कर्तुं कालः आवश्यकः। यदि आसने एकस्मिन् आसने उपवेष्टुं न शक्नोति, चिन्तयतु। एकं वज्रासनं स्वीकृत्य कदा पर्यन्तम् उपवेष्टुं शक्यते? कदाचित् सुखासने उपवेष्टुमपि कष्टं भवति। उपविशति चेत् अधिकाधिकम् अर्धघण्टां, एकघण्टाम् उपविशति चेत् अति उत्तमं। साधना करणीया अस्ति चेत् 5 घण्टाः, 8 घण्टाः, 10 घण्टाः एकस्मिन् आसने उपवेष्टव्यं भवति इति शास्त्रेषु वदन्ति। तदानीमेव अस्माकं ध्यानस्य प्रक्रिया सम्यक् भवति। एकं ध्यानं करणीयं चेत् एकम् आसनं सम्यक् आवश्यकम्, आसनसिद्धिः आवश्यकी। आसनसिद्ध्यर्थमपि उपवेष्टुं समयः आवश्यकः। इदानीम् उपवेष्टुं समयः नास्ति तर्हि घण्टां यावदपि यदि उपवेष्टुं न शक्नोति कथम् आसनसिद्धिः भविष्यति? तथैव एकं विषयं स्वीकृत्य विचारं कर्तुम् अन्यविषयाणां त्यागः आवश्यकः। तस्मिन् समये यदि बहूनि कार्याणि स्मरणे आगच्छन्ति तदा चेत् किं भविष्यति? उदाहरणं यथा सर्वे मां पृच्छन्ति, भवान् उक्तवान् किञ्चित् जपं करोतु। अहं जपं करोमि, परन्तु जपसमये एव बहवः विचाराः आगच्छन्ति। एतत् कार्यं करणीयमस्ति, एतत् अवशिष्टमस्ति, तत्र गन्तव्यमस्ति,
ह्यः एका दूरवाणी आसीत्, अहं विस्मृतवान् किं वक्तव्यमासीत्, पुत्रः बहिर्गमिष्यति, तस्मै कार्यं सूचनीयमस्ति, न चेत् तत् कार्यम् अति अनिवार्यमस्ति। सर्वेपि विषयाः यदि एतादृशं किमपि कार्यं नास्ति तर्हि इदानीं सर्वे उत्थिताः वा इतोपि शयने सन्ति। का आवश्यकता अस्ति एतादृश विचारस्य? परन्तु विचारः आगच्छति। पाकशालायां किं प्रचलति, कोऽपि अस्ति वा नास्ति? मम जपस्य समाप्ति अनन्तरं चायम् आवश्यकं, चायं करोति वा न करोति? जपं करोतु, चायं लप्स्यते, न लप्स्यते चेत् पञ्चनिमेषाभ्यन्तरे चायं सिद्धं भवति खलु। परन्तु न, अनावश्यक विचाराणाम् एका राशि एव तत्र भवति। किमर्थम् एवमस्ति? सर्वान् विचारान् त्यक्त्वा एकं विचारं केवलं जपं, मन्त्रस्य जपं कर्तुं चिन्तयामि, तस्मिन् समये जपः तु पार्श्वे तिष्ठति, अन्ये 15-20 विचाराः आक्रमणं कुर्वन्ति। एवं शान्तिः अस्ति चेत् अपि उपवेष्टुं न शक्नुमः। यदि 15 कार्याणि सन्ति तर्हि कथम् उपवेष्टुं शक्यते? गृहे पूजा प्रसंगः अस्ति, विवाह प्रसंगः अस्ति, तस्मिन् समये कथम् उपवेष्टुं शक्यते? पूजा प्रसंगः विवाह प्रसंगः नास्ति, तथापि व्यस्तता अस्ति। प्रतिदिनं अहं पश्यामि ये कार्यालयं गच्छन्ति तेषां तु प्रातः उत्थाय धावनमेव भवति, सुखेन चायमपि पातुं न शक्नोति। अत्र हिन्दीभाषायां विचार इति उच्यते, विचार चायमपि पातुं न शक्नोति, एषा स्थितिः अस्ति। एतस्मिन् यदि आत्मज्ञान विषये विचारः उत्पन्नः अस्ति तर्हि तस्य रक्षणं कथं भविष्यति? यथा अग्निकणम् अस्ति, एकम् अग्निकणं लघु अरणिमन्थनम् इति कृत्वा यज्ञक्रियासु अग्निम् उत्पादयन्ति। अथवा कदाचित् मैच बॉक्स वा लाइटर किमपि नास्ति, तदा पाषाणद्वयं स्वीकृत्य घर्षणं कृत्वा अग्निकणम् उत्पादयन्ति। तत्कणं यदि स्वीकर्तुं तस्य संरक्षणाय कार्पासः वा तादृशं किमपि नास्ति तर्हि कणम् अनुक्षणं समाप्तं भवति। यदि कार्पासः वा किमपि अस्ति तस्मिन् पतति चेत् तदेव कणम् अग्निस्वरूपं प्राप्नोति। इदानीम् अस्माकम् आत्मज्ञानस्य विचारः एतस्यां स्थितौ अस्ति, अग्निकणमेव अस्ति। अतः अत्र कार्पासरूप वातावरणं दातुं, रक्षणाय उपायं कर्तुं तदर्थं केचन उपायाः करणीयाः भवन्ति, येन शान्ततया शक्यते। गृहे यस्मिन् गृहे एकः नित्यक्रमः अस्ति, प्रातः उत्थाय प्रथमम् एकं चायम् आवश्यकं, चायस्य अनन्तरमेव दन्तधावनं, शौचादिक्रिया, तदनन्तरम् अनुक्षणमेव एकं न्यूस् पेपर् आवश्यकम्। इदानीं तु मोबाइल हस्ते अस्ति, चायात् पूर्वं मोबाइल, चाय अनन्तरं मोबाइल, स्नानात् पूर्वं मोबाइल, स्नानानन्तरं मोबाइल, कदाचित् शौचालये अपि मोबाइल, तदनन्तरं पुनः भोजनात् पूर्वं मोबाइल, भोजनसमये मोबाइल, दक्षिणहस्तेन भोजनं करोति, वामहस्तेन मोबाइल पश्यति। एवम् एतादृशं यदा जीवनमस्ति तदा तस्मिन् जीवने सः कथम् आत्मचिन्तनं कर्तुं शक्नोति? अंकुरस्य रक्षणं किम्? अंकुरं तु तद् किं वदामः, भ्रूणहत्या भवति। बालः उदरात् बहिरागत्य मरणं प्राप्नोति चेत् बालहत्या, उदरे एव मरणं प्राप्नोति चेत् भ्रूणहत्या इति उच्यते। अर्थात् गर्भतः विचारः अंकुरं गर्भतः बहिर्नागतं मरणं प्राप्तम्, एषा स्थितिः। अतः तस्य रक्षणार्थं किं करणीयम्? एकं योग्यं वातावरणम् आवश्यकं भवति। गृहं त्यक्त्वा बहिर्गमनस्य आत्मज्ञानेन सह एषः सम्बन्धः अस्ति। गृहत्यागः इति अनिवार्यः न। यदि गृहे उत्तमं वातावरणं शक्यते चेत् निर्मातव्यम्, यदि न शक्यते तर्हि अन्यत् किमपि स्थानं द्रष्टव्यम्। अस्तु, क्रमशः चिन्तयामः तद्विषये। आहत्य काञ्चन अंशान् अहम् उक्तवान्। विशेषतः किञ्चित् पॉइंट रूपेण वदामि चेत् विभिन्नानि उत्तरदायित्वानि भवन्ति, तस्मात् बहिर्गमनम् आवश्यकमिति भवति। गृहादि निवेशः भवति, अर्थात् गृहं प्रति
वयं प्रायः किं वदामः, कुत्रचित् बहिर्गच्छामः चेत् वयं वदामः निद्रा न आगता। किमर्थं? स्थानं परिवर्तितं किल। स्वस्य शय्या भवति चेत् निद्रा आगच्छति, स्वस्य शय्या पुनः स्वप्रकोष्ठे अस्ति चेत् निद्रा आगच्छति, पुनः स्वगृहे अस्ति चेत् निद्रा आगच्छति। स्वगृहं नास्ति, स्वप्रकोष्ठः नास्ति, स्वशय्या नास्ति, गृहेपि प्रकोष्ठ परिवर्तितः चेत् निद्रा नागच्छति। एतदस्ति गृहनिवेशः, अर्थात् गृहेण सह तथा सम्बन्धः अस्ति यत् एकदिनस्य कृते अपि गृहं त्यक्तुं क्लेशः, गृहनिवेशः भवति। अनन्तरं मनसि बहवः विचाराः भवन्ति, तेन एकाग्रचित्तता न प्राप्यते। अनावश्यक कार्याणाम् अपि भारः भवति। एकं कार्यं कर्तुं गच्छति, गृहजनाः 15 कार्याणि वदन्ति, एतदानयतु तदानयतु, वस्तुतः तेषाम् आवश्यकता नास्ति, तथापि आनयतु। ततोपि अन्यानि अपि कार्याणि अनावश्यककार्याणि भवन्ति, आवश्यककार्याणि अवगन्तुं शक्नुमः। आत्मविचारङ्कुरस्य कृते रक्षणं व्यवहारे शक्यं न भवति, तदर्थं किंचित मुक्तता आवश्यकी। अतः इदानीं गृहे द्विधा भवति, एकं तु कर्तव्यं, द्वितीयम् आसक्ति। गृहे आसक्तिः अस्ति चेदपि कष्टं, गृहे कर्तव्यम् अस्ति चेदपि कष्टम्। आसक्तिः अस्ति, गृहे तिष्ठति, अनन्तरं किंचित् पश्यति, अस्तव्यस्ततां द्रष्टुं न शक्नोति, करणीयं, स्वयमेव पुनः पतति। एतदर्थम् एकान्तवासस्य आवश्यकता भवति। अतः एकान्तवासस्य आवश्यकता निमित्तम् एव एतद्वाक्यमस्ति, निजगृहात् तूर्णं विनिर्गम्यताम् इति। अस्तु, इति एकः मुख्यविषयः। इदानीं किञ्चित् परम्परानुगुणं चिन्तयामः। चत्वारः आश्रमाः सन्ति, ब्रह्मचर्याश्रमः, गृहस्थाश्रमः, वानप्रस्थाश्रमः, सन्न्यस्ताश्रमः इति क्रमः अस्ति। ब्रह्मचर्याश्रमे कार्यमस्ति अस्माकं विद्याभ्यासः। विद्याभ्यासं समाप्य मातुः पितुः सेवा, गृहस्य उत्तरदायित्वं, समाजस्य उत्तरदायित्वं, अतः समाज संरक्षणं, समाज संवर्धनं, कुटुंब पोषणं, कुटुंब वर्धनम्, एतादृश कार्याणि ये पितरः अस्मान् पाठयन्ति, तेषामपि अपेक्षाः भवन्ति, अपेक्षाः पूरयितुं सः अवसरः अस्ति। 9 मासं यावत् गर्भे स्थापयित्वा अस्माकं पोषणं करोति, अनन्तरं कष्टं प्राप्य अपि पोषणं करोति। भोजनार्थं धनं नास्ति चेतपि यदावश्यकं तत् पूरयितुं प्रयासं करोति। एतादृशी माता अथवा पिता अस्ति चेत् तदर्थं किमपि कृतं चेत् न्यूनमेव अस्ति, उत्तरदायित्वं भवति। अतः उत्तरदायित्वं वोढुम्, एतादृश ऋणं सर्वं समापयितुं सः अवसरः भवति गृहस्थाश्रमः। मातुः पितुः इच्छानुसृतं कार्याणि, तेषां पोषणाय उद्योगः, व्यापारः वा यत्किमपि अस्ति कार्यं भवति, तेन स्वस्यापि इच्छाः पूर्णाः भवन्ति। ततः पुनः इदानीम् एवरेज यदि 100 वर्षाणाम् आयुष्यम् इति उच्यते, 100 जीव शरदो वर्धमानः, अतः आशीर्वादमपि तथैव दद्मः वयं, तदा 25 वर्षाणि विद्याभ्यासाय, 25 वर्षाणि गृहस्थाश्रमनिमित्तं, 25 वर्षाणि वानप्रस्थनिमित्तं, 25 सन्न्यस्तनिमित्तम्, एवं भागचतुष्टयं कृतं। तदा 50 वयसि यदा प्रविशामः तदा अस्माकं कार्यं भवति शनैः शनैः गृह उत्तरदायित्वेभ्यः मुक्तिः। इदानीं गृहे बालाः ज्येष्ठाः सन्ति, तेभ्यः कार्यं दातव्यं, तेषां प्रमुखम् उत्तरदायित्वं, मार्गदर्शनमेव अस्माकं कार्यम्, अन्यत् सर्वं तेषां भवतु। तत्र यदि कुत्रचित् कार्यं सम्यक् न अभवत्, दोषः जातः, तदानीं क्षन्तव्याः ते,
तदनुसारम् अतः आवश्यकतानुगुणं वक्तव्यं, तर्जनम् इत्यादिकम् आवश्यकं नास्ति, अनुभवेन ते पठिष्यन्ति ज्ञास्यन्ति। एवं अस्माकम् उत्तरदायित्वं भवति, पितुः उत्तरदायित्वम् एवं, मातुरपि उत्तरदायित्वम् एवमेव। एवं यदा माता तदानीं पुत्रवधूः अस्ति चेत् अस्माकम् आल्मिरायाः कुञ्चिका, कपाटिकायाः कुञ्चिका, गृहस्य कुञ्चिका अर्थात गृहस्य संपूर्णम् उत्तरदायित्वं भारः तस्यै दातव्यम्। सर्वमपि ददाति परन्तु आभूषणं स्थापितमस्ति तस्य कुञ्चिकां न ददाति, तदपि अयोग्यं, तदपि दातव्यं। संपूर्णं गृहं दातव्यम्। इदानीं गृहस्य सञ्चालनं तस्याः आधारेण भवतु, परन्तु अस्माकं सज्जता न भवति, वयं त्यक्तुमेव न इच्छामः। अतः वानप्रस्थविषये चिन्तनं प्रायः समाप्तं भवति। तस्मिन् समये किं करणीयं भवति? वानप्रस्थसमये किमस्ति, अस्माकं समीपे यत् कौशल्यम् अस्ति तादृशं किञ्चित् गृहे, किञ्चित् समाजे, वने वा एवं किञ्चित् बैलेंस करणीयं। गृहे स्थित्वा किं करणीयं? परिवारसदस्यानां कृते योग्यं मार्गदर्शनं करणीयं। ये बालाः सन्ति तेषां योग्यसंस्कारस्य व्यवस्था करणीया। आवश्यकं चेत् किञ्चित् बालकेन्द्रं चालनीयं, संस्कारकेन्द्रं चालनीयम्। अधिकं किमपि जानाति, गणितं जानाति वा, विज्ञानविषये तस्य अधिकं ज्ञानमस्ति चेत् बालान्, तादृशबालान् स्वीकृत्य ट्यूशन् इव तेषां तान् किञ्चित् पाठयति। किञ्चित् भगवद्गीता ज्ञानमस्ति, उपनिषद् ज्ञानमस्ति, कथादीनां ज्ञानमस्ति। ग्रामे ये सन्ति, नगरे ये सन्ति, सोसैटी मध्ये जनाः सन्ति, तैः सह कुत्रचित् उपविश्य तथा वार्तालापः, एतदपि कार्यं वानप्रस्थीयकार्यमस्ति। धनमस्ति, किञ्चित् धनव्ययं कृत्वा यत्र आवश्यकता अस्ति किञ्चित् सेवाकार्यं करोतु। किमपि नास्ति, चिकित्सालयं गत्वा ये केचन बहु निर्धनाः सन्ति, किञ्चित् ज्ञातव्यं, तेषां सहायं करणीयं, किञ्चित् फलवितरणं करणीयं, किञ्चित् भोजनवितरणं करणीयम्। एवं बहूनि कार्याणि सन्ति। एतत् कृत्वा अस्माकम् अन्तःकरणे एकः विशेषः आनन्दः उत्पद्यते, अन्तःकरणं शुद्धं भवति। अनन्तरम् अस्माकं प्लेट्फार्म्, ज्ञानस्य प्लेट्फार्म् सिद्धं भवति ज्ञानाय। ततः यदि कोऽपि विद्वान् अस्ति, सद्गुरुः अस्ति, तस्य समीपं गत्वा किञ्चित् अध्ययनं कर्तुम् अस्माकं मनः सिद्धं भवति। एवं वानप्रस्थ आश्रमे एतादृशकार्याणि भवन्ति। अनन्तरं सन्न्यस्ताश्रमे, सन्न्यासाश्रमे इत्युक्ते गृहस्य सर्वमपि कार्यं त्यक्त्वा एकमात्रं केवलम् अध्यात्मयात्रा। यदि सः इच्छति तर्हि तीर्थयात्रां करोतु। तीर्थयात्रां कृत्वा कुत्रचित् एकम् उत्तमं स्थलम् अस्ति, साधनानिमित्तम् उपविश्य साधनां करोतु। योगः पठनीयः, योगं पठतु, योगाभ्यासं करोतु। एवं सन्न्यासाश्रमस्य अर्थः एवं नास्ति यत् सर्वं त्यक्त्वा केवलं स्वस्य सुखार्थम् अटनं करणीयम्। स्वस्य सुखमपि त्यक्त्वा केवलम् आत्मचिन्तनं करणीयं। वस्तुतः आत्मचिन्तनं यदा कुर्मः तदा सुखस्य बहिष्टात् कुतश्चित् सुखस्य अपेक्षाः न भवन्ति एव। एवं चत्वारः आश्रमाः सन्ति। मोक्षपुरुषार्थाय चतुर्थः सन्न्यासाश्रमः। इदानीं क्रमेण प्रवेशः अस्ति, अर्थात् यथा मया उक्तमासीत्, उदाहरणं रघुवंशस्य अस्ति। शैशवेभ्यस्त विद्यानां, यौवने विषयैषिणां, वार्धके मुनिवृत्तीनां, योगेनान्ते तनुत्यजां। बाल्यकाले शैशवकाले विद्याभ्यासः, ततः युवावस्थायां गृहादि उत्तरदायित्वं, राज्यसञ्चालनम् अथवा राज्यान्तर्गतं यत्किमपि उत्तरदायित्वम् अस्ति, धनार्जनं, स्वकौशल्यानुसारं कार्यं। वार्धके अर्थात तृतीये चरणे मुनिवृत्तीनाम् इव जीवनं। यथा मुनयः
जीवन्ति तद्वज्जीवनम, अर्थात केवलं समाजोपयोगी कार्यं किंचित समाजाय कार्यं करोति आत्मशुद्ध्यर्थम, अनन्तरम अंकुरम इव प्राप्तः यः विचारः अस्ति तस्मिन् विषये चिन्तनम् अध्यात्म चिन्तनं करोति, भगवद्गीता अध्ययनं करोति, विचारं करोति। अन्ते योगेन तनुत्यजां चतुर्थे आश्रमे सर्वमपि त्यक्त्वा योगावस्थायां स्थित्वा ते एवं कुर्वन्ति स्म, अर्थात सर्वम अपि सर्वविधमपि कार्यम् एकस्मिन् पार्श्वे स्थाप्य केवलम् आत्मचिन्तनं करणीयम्। तदर्थं यद् आवश्यकं तावदेव भवतु, तदर्थं रोटिका आवश्यकी, भोजनम् आवश्यकं, व्यवस्था भवति, तदर्थं द्वित्राणि वस्त्राणि आवश्यकानि, व्यवस्था भवति, तदर्थं अलङ्काराणाम् आवश्यकता नास्ति, तदर्थं वाहनानाम् आवश्यकता नास्ति, तदर्थं गमनागमनस्य आवश्यकता नास्ति, कदाचित् गमनं भवति, व्यवस्था भवति, एवं विचिन्त्य जीवनं भवति। अतः इति क्रमेण एकः प्रवेशः अस्ति। अन्यः अस्ति व्युत्क्रम प्रवेशः। व्युत्क्रम प्रवेशः इत्युक्ते यदा मनसि वैराग्यम् उत्पद्यते तदा सः संसारात् निवृत्तः भवति। एतदर्थं वेदेषु मंत्राः सन्ति। एतमेव प्रव्राजिनो लोकमिच्छन्तो ब्राह्मणाः प्रव्रजन्ति, अर्थात एतमेव आत्मानमिच्छन्तः प्रव्राजिनः प्रकृष्टं व्रजन्ति प्रव्राजिनः। ये प्रव्राजिनः अर्थात सन्यासिनः वैराग्यवन्तः एतमेव लोकमिच्छन्तः आत्मलोकं ब्रह्मलोकमिच्छन्तः, अर्थात ब्रह्मणः विषये ये चिन्तनं कुर्वन्ति ते ब्राह्मणाः ते प्रव्रजन्ति। प्रव्रजन्ति अर्थात सर्वमपि त्यक्त्वा सन्यासं स्वीकुर्वन्ति। अतः कथमिति यदः विरजेत् तदः प्रव्रजेत् गृहाद्वा वनाद्वा इति श्रुति वेदमन्त्रः अस्ति। यदः अर्थात यस्मिन् काले वैराग्यम् उत्पद्यते तदः प्रव्रजेत्, तस्मिन् काले एव सर्वं त्यक्त्वा ते गच्छन्ति। सः विद्याभ्यासं समाप्य सन्यासं स्वीकर्तुं शक्नोति, अथवा गृहस्थाश्रमं समाप्य सन्यासं स्वीकर्तुं शक्नोति, अथवा वानप्रस्थं समाप्य सन्यासं स्वीकर्तुं शक्नोति। कथंचित् अपि वैराग्य विषये तथा अस्ति, सन्यास विषये तथा अस्ति। अतः तेषां चिन्तनं किं भवति? किं प्रजया करिष्यामो येषां नोयमात्मायं लोकः, यस्य कृते अयम आत्मा एव लोकः अस्ति सः प्रजया अर्थात विवाहादिकं कृत्वा प्रजोत्पत्तिं कृत्वा किं करिष्यति इति चिन्तयति। किमपि प्रयोजनं नास्ति। प्रजोत्पत्तिः पुत्रोत्पत्तिः आगामी जीवनस्य पुण्यप्राप्त्यर्थमस्ति, पुण्यलोकप्राप्त्यर्थमस्ति, मुक्त्यर्थमस्ति। अहम न इच्छामि पितृलोकम, अहम न इच्छामि देवलोकम, अहम न इच्छामि स्वर्गलोकम, अहम न इच्छामि ब्रह्मलोकम, तर्हि मया तदर्थं किमर्थं प्रयासः करणीयः? आवश्यकता नास्ति। मम तु आत्मलोकः ब्रह्म इत्युक्ते चैतन्यलोकः परमात्मलोकः एव मम लोकः अस्ति, किमपि आवश्यकं नास्ति। एवं कृत्वा ये ब्रह्मचारिणः सन्ति ते ब्रह्मचर्यं समाप्य अथवा गृहस्थाश्रमं प्रविश्य गृहस्थाः जाताः, ततः यदि विचारः तर्हि ततः गृहस्थाश्रमं समाप्य वानप्रस्थाः जाताः, ततः यदि वैराग्यम् उत्पद्यते ततः कुतश्चिदपि एवं चत्वारः आश्रमाः चतुर्णां सन्ति। ब्रह्मचारिणाम् आश्रमः, गृहस्थीनाम् आश्रमः, वानप्रस्थीनाम् आश्रमः, सन्न्यस्तानाम् आश्रमः इति उच्यते। आशयः कः? एतद् यदुक्तं तस्य तात्पर्यं किमस्ति? तात्पर्यम् एतदेव अस्ति, आत्मचिन्तनाय ब्रह्मचिन्तनाय अस्माकम् एषा एका मानसिकी अवस्था अस्ति। मया पूर्वमेव उक्तम्, आत्मज्ञानार्थं गृहं त्यक्तव्यम् एव इति अनिवार्यं नास्ति। परंतु यदि गृहस्य वातावरणं आत्मज्ञानाय अर्थात तच्चिन्तनाय नास्ति चेत् त्यक्तव्यं भवति। अत्र किमस्ति, कुत्रचित् यदि कश्चन उपदेशकः विद्वान् अस्ति,
सः किमपि पाठयितुं शक्नोति तर्हि तस्य समीपे कश्चन ग्रन्थः पठनीयः। एतस्मिन् काले तु वयम् अन्यत्र दूरम् अगत्वापि गृहे उपविश्य उपकरणमाध्यमेन पठितुं शक्नुमः। तथापि शक्यते चेत् एकस्मिन् प्रकोष्ठे स्वात्मानम् एकत्र स्थापयित्वा अन्ये केऽपि विक्षेपं न कुर्वन्तु तथा उपविश्य पठनं करणीयम्। अस्माकं पूजा पाठः ध्यानं जपः तत्सर्वं करणीयमस्ति। प्रातः शीघ्रम् उत्थाय गृहस्य एकस्मिन् प्रकोष्ठे एकस्मिन् कोणे यदि सुखेन उपविश्य कर्तुं शक्यते बहु उत्तमं। तदेव गृहस्य त्यागः अस्ति। अस्माकं मनसः गृहस्य त्यागः आवश्यकः। अन्यथा किं भवति, यदि मनसः गृहस्य त्यागः नास्ति तदा वनं गत्वा अपि आश्रमं गत्वा अपि किं भवति, गृहजनानां स्मरणं भवति। प्रातः काले यदा उत्तिष्ठति आश्रमे शीघ्रम् उत्थातव्यम् अतिप्रातः, तदा सः चिन्तयति अरे गृहे तु अहं सुखेन निद्रां करोमि स्म, अतः उत्थानसमये गृहस्य स्मरणं। षड्वादनं भवति उत्थानसमयः, तस्य षड्वादनं वा सप्तवादनं वा अष्टवादनं वा इति। यदा सप्त वा अष्ट वा समयः भवति तदानीं गृहे चायं लभ्यते स्म। अत्र तु चायं दातुं कोऽपि नास्ति, अरे गृहे तु चायं लभ्यते स्म, पुनः गृहस्य स्मरणं। प्रत्येक समय इदानीं बालाः विद्यालयं गच्छन्ति स्म, ते सर्वे प्रणामं कर्तुम् आगच्छन्ति स्म, बालानां स्मरणं। तस्मिन् समये कस्मिन् समये कः किं करोति स्म तस्य स्मरणम्। अर्थात् वने स्थित्वा अपि गृहं तु न त्यक्तमेव। अस्तु, अन्यथा अपि भवति। गृहे प्राणिनां भयं नास्ति, पशूनां भयं नास्ति, सर्पस्य भयं नास्ति, वृश्चिक भयं नास्ति। वने अस्ति चेत् वने तु गृहमेव नास्ति। तत्र तु सिंहः अपि आगन्तुं शक्नोति, व्याघ्रोऽपि आगन्तुं शक्नोति, कदाचित् सर्पः प्रविशति। अतः सर्पभयं, वृश्चिकभयं, गजभयं, सिंहभयं, व्याघ्रभयं, भयकारणात् अपि वने शान्ततया उपवेष्टुं न शक्नोति। यस्य मनसि शान्तिः नास्ति सः कुत्रापि शान्तिं प्राप्तुं न शक्नोति। अतः मनसः एव विषयः अस्ति। एषा अवस्था मानसिकी अवस्था अस्ति। आहत्य आत्मचिन्तनाय गृहे वा अथवा यत्र कुत्रापि किञ्चन एकं स्थानं भवेत् यत्र सर्वव्यवहाराणां विच्छेदनं कृत्वा उपवेष्टुं शक्नुयाम इति। अस्माभिः उपविश्य तथा कर्तुं शक्यं भवेत्। सुखेन चिन्तनं कर्तुं भवेत्। दूरवाणी न पीडयेत्, गृहजनाः न पीडयेयुः। कदाचित् गृहजनाः वदन्ति सुखेन भवान् साधनं भवति, साधनं करोतु, चिन्ता मास्तु, अहं कार्याणि पश्यामि, साहाय्यं कुर्वन्ति, परन्तु अस्माकं मनः एव पलायनं करोति। अतः मनः पलायनं न कुर्यात् इत्यादि व्यवस्था यथा येन प्रकारेण भवेत् तदावश्यकमस्ति। निजगृहात् पूर्णं विनिर्गम्यताम् इत्युक्ते सर्वकार्येभ्यः शीघ्रं बहिरागत्य आत्मचिन्तनस्य कृते यत्किमपि करणीयमस्ति तत् करणीयम्। तत् किं करणीयमिति अग्रिम सोपाने वदिष्यति। इदानीं किञ्चित् कालः अस्ति, अतः केषां यदि केषाञ्चन कोऽपि प्रश्नः अस्ति चेत् प्रष्टुं शक्नुवन्ति। अनम्यूट कृत्वा प्रष्टुं शक्यते। स्वामीजी, अहं तत्र पुरुषार्थचतुष्टयं, नो नाट् पुरुषार्थ, अस्माकम् आश्रमचतुष्टयं अहं सर्वदा कौमारं, ब्रह्मचार्यं, गृहस्थं, वानप्रस्थम् इत्येव श्रुतवती सर्वदा। भवतः प्रथमवारम् अहं वानप्रस्थं सन्यासम् इति श्रुतवती, फस्ट् टैम्। सो एतत् अस्माकं कल्चर् मध्ये किमपि कुत्रापि एकं यूनिफार्मिटी कुत्रापि न भवति वा? सर्वत्र एतादृशं, ऐ मीन् सम् टीचर् मस्ट हव् सेड् कि दिस् इस् द फोर्। भवान् यत् उक्तवान् तत् असत्यमिति न वदामि, दट् इस् नाट् वाट् ऐ एम् ट्रैङ्ग् टु से। भवती पुनः वदतु, भवती किं श्रुतवती? कौमार्यं, कौमार्यं, ब्रह्मचार्यम् इत्युक्ते यदा पठनार्थं गच्छति दट् इस् अ डिफ्रेण्ट् स्टेज्, तावत् पर्यन्तं भिन्नं स्टेज् अस्ति। एवम् अस्ति।
कौमार्यं ब्रह्मचर्यम् इति वदामः चेत् ब्रह्मचर्यस्य अन्तर्गतमेव कौमार्यम् अस्ति। कुमारावस्था यदा भवति तदा गुरुकुलप्रवेशः न भवति। गुरुकुलप्रवेशस्य कृते किञ्चन वयः आवश्यकं भवति। अतः कुमारावस्था कौमार्यम् इत्युक्ते बालः यदा शिशुः नास्ति, किञ्चित् वर्धितः, पादाभ्यां चलनं धावनं शक्नोति, क्रीडां कर्तुं शक्नोति, अतः क्रीडाकालः यः अस्ति तस्मिन् काले सः क्रीडति भिन्नभिन्नरीत्या बालैः सह, बालमित्रैः सह। अनन्तरं गुरुकुलं प्रविशति। यदा गुरुकुलं प्रविशति तदा तस्य सा कुमारावस्था या अस्ति, सा कुमारावस्था शिष्यत्वेन परिणमते। सा कुमारावस्था यदा शिष्यत्वेन परिणमते तदानीम् अस्ति सः कुमारः एव, परन्तु कुमारः इदानीम् अन्यत् सर्वं त्यक्त्वा केवलम् आचार्यस्य गुरोः इच्छानुसारमेव जीवनं जीवति। किञ्चित् त्यागपूर्ण जीवनं, सामूहिक जीवनं। गृहे केवलं गृहजनाः सन्ति अथवा ग्रामे नगरे केवलं ग्रामनगरजनाः सन्ति। यदा गुरुकुलं गच्छति तदा भिन्न भिन्न ज्ञातिजनाः भवन्ति। ब्राह्मणाः, क्षत्रियाः, वैश्यादयः भिन्न भिन्नाः भवन्ति। भिन्न भिन्न वयसः जनाः भवन्ति। भिन्न भिन्न व्यवहारं कुर्वन्तः अपि जनाः भवन्ति। अर्थात् तेषां मध्ये सामूहिक जीवनं भवति। पुनः तत्र ये दुर्गुणाः सन्ति तेषां त्यागस्य शिक्षणं भवति। परस्परं सद्गुण प्राप्ति शिक्षणं भवति। अन्यस्य दुर्गुणं दृष्ट्वा एव मयि दुर्गुणः अपि अस्ति इति ज्ञायते। अन्यथा स्वस्य दुर्गुणं कोऽपि कथं जानाति? कोऽपि वदति चेत् जानाति एतद् अयोग्यम् उक्तं कृतम्, अथवा कस्यचित् व्यवहारं दृष्ट्वा अवगच्छति, अरे रे एवं तु मयापि व्यवह्रियते, अयोग्यमस्ति, तदा एव जानाति। अतः व्यवहारं पठति। एवं आहत्य तस्मिन् समये या अवस्था अस्ति सा अवस्था तस्य ब्रह्मचर्यावस्था अस्ति। अतः शास्त्रेषु ब्रह्मचर्याश्रमः इति उच्यते। कौमारावस्था अनन्तरं शिक्षायाः कृते या अवस्था तत्सर्वम् आहत्य कुमारः एव अस्ति। अतः तावत् कालपर्यन्तं राजपुरुषाः राजकुमाराः इति उच्यन्ते। अनन्तरं ते युवराजाः भवन्ति। यदा युवराज्य पठनं समाप्य युवराज्याभिषेकः भवति तदा कुमारतः युवराजः भवति। एवं एषा एका अवस्था। तदनन्तरं गृहस्थाश्रमे प्रविशन्ति, गृहस्थाश्रमं प्रविशन्ति। अतः गृहस्थाश्रमिणः, ततः वानप्रस्थाश्रमिणः, ततः सन्न्यस्ताश्रमः इति उच्यते। अतः सन्न्यस्ताश्रमः। एवं शास्त्रेषु एषा व्यवस्था अस्ति, सर्वत्र अस्ति। धन्यवादः महोदय। जी। एकः श्लोकः समाप्तः भवति। अद्य प्रथमः श्लोकः समाप्तः। अत्र 8 साधनानां वर्णनम् आसीत्। तानि साधनानि अस्माभिः श्रुतानि। तस्मिन् विषये कदाचित् किञ्चित् दीर्घं जातं स्यात्, परन्तु विषयः किञ्चित् तथा अस्ति। यदि प्राथमिकं किञ्चित् सम्यक् अवगतं तर्हि उपनिषदादि अध्ययनसमये अस्माकम् अनुकूलता अधिका भवति। तदर्थं यदि एतस्मिन् विषये भवतां सर्वेषां कोऽपि अभिप्रायः अस्ति चेत् वक्तुं शक्यते। सप्ताहे एकदिनं कक्षा अस्ति। एतावता केनापि न उक्तम् एकदिनं पर्याप्तं नास्ति, किञ्चित् अधिकम् आवश्यकम्। अतः मयापि किमपि न पृष्टं। यथा प्रचलति तथा प्रचलतु इति चिन्तयित्वा
अहं न जानामि एतेन भवतां मनसि कः प्रभावः अस्ति, कारणम् अस्माकं परस्परं वार्तालापः न भवति, समयः अपि न भवति, अतः भवतां कः अनुभवः कथमस्ति तदपि किञ्चित् श्रोतुम् इच्छामि स्म। नमस्ते गुरुवर्य, मम प्रश्नः आसीत् आत्मेच्छा विषये सन्देहः इति वक्तुं शक्यते। यदा कदापि आत्म इच्छा मनसि उदेति तथा प्रवृत्तिः भवति कस्यचित् रीत्या कस्याञ्चित् रीत्या भवति प्रवेशः शास्त्रपठने वा पूजने वा उपासना विषये वा किमपि दाम्पत्य मध्ये यदि आत्म इच्छा एकस्मिन् समये एकस्मिन् काले न भवति तदा क्लेशः भवति तयोः मध्ये। एकः तु आत्म इच्छा विषये अधिका प्रवेशं करोति, एकः तु गृहसम्बन्धि विषये एव मग्नः अस्ति। तादृशक्लेशस्य निवारणं कथम् इति। सत्यं, तदर्थम् अहं चिन्तयामि दाम्पत्यजीवने कथमस्ति, परस्परं ट्यूनिङ्ग् बहु आवश्यकं भवति। अतः ज्येष्ठाः वदन्ति दाम्पत्यजीवनम् इत्युक्ते ऑल टाइम एडजस्टमेंट जीवनम्। परस्परं द्वयोर्मध्ये एडजस्टमेंट सर्वदा द्रष्टव्यं भवति, अर्थात् उभयोः अपि उत्तरदायित्वम्, उभयस्यपि उत्तरदायित्वम् अस्ति। पतिः तस्यापि उत्तरदायित्वं भवति, पत्न्याः विषये चिन्तयेत्, पत्नी तस्यापि उत्तरदायित्वं भवति, पत्युः विषये चिन्तयेत्। अतः तत्र द्वयोः मध्ये सामञ्जस्यं तदा भवति यदा कुत्रचित् विचारे घर्षणमस्ति, तदा यद्यपि विचारः बहु उत्तमः परन्तु घर्षणमस्ति इति कृत्वा तदा तस्य विचारस्य कृते इदानीं डिस्कस् कर्तुम् एषः कालः नास्ति। कदाचित् सः कालः आगमिष्यति, तदा तस्मिन् विषये चर्चा भवेत्। एवं कृत्वा द्वयोः मध्ये सामञ्जस्यम् एडजस्टमेंट आवश्यकं भवति। यदि जीवने एवम् अस्ति, कदाचित् एवं नापि भवति, बहु प्रयासं कृत्वापि न भवति, तदानीं प्रबल प्रारब्धमस्ति, ऋणानुबन्धः अस्ति, परस्परं कस्यचित् जीवनस्य वयं न जानीमः कः व्यवहारः योग्यः स्यात्, तस्य परिणामः अस्ति। इदानीं परस्परं तद्दातुं सुखं दुःखं दातुमिति, यद्यपि द्वाभ्यां सुखी रूपेण स्थातव्यम् आसीत्, तथापि कस्माच्चित् दुःखं प्राप्यते इति भवति चेत् तदा पूर्वकृतकर्मणां प्रारब्धफलम् इति चिन्तयित्वा तत्र ईश्वरस्य प्रार्थना करणीया, येन एतत् सर्वं सम्यक् भवेत्। भवति अपि अस्माकम् अनुभवः अस्ति, बहवः अस्माकं साधकाः आगच्छन्ति, येषां जीवने तथा विपरीतव्यवहारः, परं यदा ते श्रवणं कुर्वन्ति, भगवद्गीता श्रवणं कुर्वन्ति, अनन्तरं ते एतादृशं विषयं यदा शृण्वन्ति, तेषां व्यवहारेषु महत् परिवर्तनं दृश्यते, शक्यते। अतः किमस्ति, व्यवहार परिवर्तनाय अनुकूलता किंचित यथा भवेत्। कदाचित् पत्नी कुत्रचित् सत्संगं करोति, पत्युः इच्छा नास्ति, परन्तु पतिः प्रापयितुं शक्नोति वा? एकदिनं प्रापयति, एकदिनं दिनद्वयम् एवं किमपि द्वित्रिवारं प्रापयति, एकवारं पत्नी वदति किञ्चित् 10 निमेषम् उपविश्य गच्छतु, का हानिः? 10 निमेषम् उपविशति, एकं विचारं प्राप्नोति चेत् क्लिक् भवति चेत् अनन्तरं तस्य इण्ट्रेस्ट् अपि भवितुम् अर्हति, मनसि अस्ति, अन्तःकरणे भवति, भवितुम् अर्हति। एवं कृत्वा अवसरः दातव्यः। अस्तु, एतत्तु तादृशविषये। इदानीं भवत्याः यः प्रश्नः अस्ति, द्वयोः मध्ये कदाचित् एकस्य, यदि अस्माकं सामञ्जस्यम् अस्ति
तर्हि वक्तव्यं पश्यतु भवतः सुखस्य कृते यद् आवश्यकम् अहं करोमि खलु। भवते चायम् आवश्यकम् अहं भवान् यदा वदति ददामि। भोजने भवान् यद् इच्छति यदा इच्छति अहं ददामि किल कृत्वा। इदानीं मम भोजने चाये सुखं नास्ति तथापि भवता सह अहम् उपविश्य सुखं तद् चायं पिबामि किल। इदानीं मम सुखम् एतस्मिन् अस्ति भवान् उपविशतु इति न वदामि परन्तु मम कृते किञ्चित् आनुकूल्यं करोतु इति इच्छामि चेत् कर्तुं शक्यते खलु। एवं वदामः चेत् अहं न चिन्तयामि जीवने तादृशः कोऽपि स्यात् यः तथा न कुर्यात् इति। कर्तुं शक्यते। अतः तद्विषये अस्माकं श्रवणं यदस्ति शास्त्रश्रवणं स्वाध्यायः तस्मिन् विषये यत् श्रुतम् अस्ति तस्य उपयोगः अर्थात् अस्माकं भाषायामपि प्रेम प्रतिशब्दं प्रेम स्नेहः स्नेहः प्रेम इत्युक्ते निश्चलं निश्चलता भवेत् निष्कपटता अस्माकं प्रतिशब्दं यदि बहिरागच्छति तर्हि महान् कपटी जनः अपि अस्माकं पुरतः साधु भवति। उदाहरणमस्ति वनेषु ऋषयः कदाचित् चित्राणि पश्यामः कश्चन मुनिः ऋषिः वृक्षस्य अधः उपविष्टः अस्ति पुरतः व्याघ्रः सिंहः गजः मार्जालः शुनकः सर्वे सर्पः सर्वे मूषकः सर्वे उपविष्टाः सन्ति। कथं शक्यं तद्? एकस्य प्रबल सात्विक मानसिकतायाः कारणेन वने सर्वेषां मानसिक परिवर्तनं जातमस्ति। यदि गृहे एकस्यपि प्रबल पॉजिटिव चिन्तनम् अस्ति शुद्ध सात्विक चिन्तनम् अस्ति निश्चलं निष्कपट चिन्तनम् अस्ति तर्हि गृहे निश्चयेन शनैः शनैः तस्य प्रभावः तस्य तरङ्गं सर्वत्र व्याप्यते गृहे परिवर्तनं भवत्येव इति अनुभवः अस्ति। सत्सङ्गस्य सः अनुभवः चिन्तन परिवर्तनेन अन्य जनानामपि चिन्तने सात्विकता पॉजिटिवनेस आगच्छति। एवं किमपि कर्तुं शक्यते। बहु धन्यवादः। केनापि किमपि प्रष्टव्यमिति अस्ति? तर्हि आगामी सप्ताहे इत्युक्ते सप्ताहान्ते पुनः भवतां शुक्रवासरे मम शनिवासरे द्वितीयस्य श्लोकस्य प्रारम्भं कुर्मः। संगः सत्सु विधीयतां भगवतो भक्तिर्दृढाधीयतां शान्त्यादिः परिचीयतां दृढतरं कर्माशु संत्यज्यतां सद्विद्वानुपसृप्यतां प्रतिदिनं तत्पादुका सेव्यतां ब्रह्मैकाक्षरमर्थ्यतां श्रुतिशिरो वाक्यं समाकर्ण्यताम्। इदानीम् अग्रे कथं सत्सङ्गः करणीयः तस्य कः माध्यमः कुत्र गन्तव्यं कः अन्वेष्टव्यः तस्मिन् समये किं किं करणीयम् इति अग्रिमश्लोके पुनः अष्टसाधनाः उच्यन्ते। पुनः अष्टसाधनाः उच्यन्ते। तर्हि समापयामः। जी ओम कोऽपि प्रश्न किमपि वक्तुम् इष्टवती? ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम।